श्रीमद्भागवत पाठविधिः। स्नातः शुचिर्भूत्वा प्राणानायम्य तिराचम्य च मङ्गलपाठपूर्वकं भगवन्तं प्रणमेत। तदनु सञ्चितैः षोडशोपचारैः मानसोपचारैर्वा व्यासं शुकं वासुदेवं श्रीमद्भागवतग्रन्थं च सादरं सविनयं भक्तिभावं सम्पूजयेत्। ततः पाठारम्भात् प्राक् ॐ नमो भगवते वासुदेवाय इति 12 ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा इति गोपालमन्त्रं वा अष्टोत्तरं 100 जपेत्। पञ्चादेवं विनियुञ्जीत। विनियोगः। ॐ अस्य श्रीमद्भागवताख्यस्तोत्रमन्त्रस्य नारदऋषिः बृहती छन्दः। श्रीकृष्णः परमात्मा देवता ब्रह्मबीजं भक्तिः शक्तिः ज्ञानवैराग्ये कीलकं मम श्रीमद्भगवत्प्रसादसिद्ध्यर्थं पाठे विनियोगः। ऋष्यादिन्यासः। नारदर्षये नमः शिरसि बृहतिश्छन्दसे नमः मुखे। श्रीकृष्णपरमात्मदेवतायै नमः हृदि ब्रह्मबीजाय नमः गुह्ये भक्तिशक्तये नमः पादयोः ज्ञानवैराग्यकीलकाय नमः नाभौ श्रीमद्भगवत्प्रसादसिद्ध्यर्थं पाठे विनियोगाश्च। नमः सर्वाङ्गे 12 हृदयाद्यङ्गन्यासं करन्यासं च कुर्यात् अथवा धूमपितरिङ्गिताङ्गन्यासकरन्यासौ विदध्यात्। अङ्गन्यासः। ॐ क्लां हृदयाय नमः। ॐ क्लीं शीर्षे स्वाहा। ॐ क्लूं शिखायै वौखट। ॐ क्लैं कवचाय हुं। ॐ क्लौं नेत्रत्रयाय वौखट। ॐ क्लः अस्त्राय फट। करन्यासः। ॐ क्लां अंगुष्ठाभ्यां नमः। ॐ क्लीं तर्जनीभ्यां नमः। ॐ क्लूं मध्यमाभ्यां नमः। ॐ क्लैं अनामिकाभ्यां नमः। ॐ क्लौं कनिष्ठिकाभ्यां नमः। ॐ क्लः करतलकरपृष्ठाभ्यां नमः। अथ ध्यानम्। कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे भरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणिः अस्ति स्वस्तरुणीकराग्रविगलत् कल्पप्रसूनाप्लुतं वस्तु प्रस्तुतवेणुनादलहरी निर्वाणनिर्व्याकुलं स्त्रस्तस्तस्तनिबद्धनी विविलसत् गोपीसहस्रावृतम् हस्तन्यस्तनतापवर्गमखिलो धारं किशोराकृति इत्येवं ध्यात्वा पाठमारभेत्। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवतमाहात्म्यं। कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे पृथासुतम्। अथ प्रथमोऽध्यायः।
सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नमः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातरया जुहाव पुत्रेति तन्मयतया स्तरवोऽभिनेदो स्तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नैमिषे सुतमासीन अभिवाद्य महामतिं कथामृतरसास्वाद कुशलः शौनको ब्रवीत्। शौनक उवाच अज्ञानध्वांसविध्वंस कोटिसूर्यसमप्रभ श्रुताख्याहि कथासारं मम कर्णरसायनं। भक्तिज्ञानविरागाप्तो विवेको वर्धते महान् मायामोहनिरासश्च वैष्णवैः क्रियते कथम्। इह घोरे कलौ प्रायो जीवश्चाशुरताङ्गतः क्लेशाक्रान्तस्य तस्यैव शोधने किं परायणम्। श्रेयसां भगवत् श्रेयसां यद्भविश्रेयः पावनानां च पावनं कृष्णप्राप्तिकरं शश्वत् साधनं तत्त्वदधुना। चिन्तामणिर्लोकसुखं सुरद्रुः स्वर्गसम्पदं प्रयक्षति गुरुः प्रीतो वैकुण्ठं योगिदुर्लभम्। सूत उवाच प्रीतिः शौनकचित्ते ते यतो वच्मि विचार्य च सर्वसिद्धान्तनिष्पन्नं संसारभयनाशनं। भक्त्योगवर्धनं यच्च कृष्णसन्तोषहेतुकं तदहं ते विधास्यामि सावधानतया शृणु। कालव्यालमुखग्रास त्रासनिर्नाशहेतवे श्रीमद्भागवतं शास्त्रं कलौकीरेण भासितम्। एतस्मादपरं किञ्चित् मनः शुद्धेन विद्यते जन्मान्तरे भवेत् पुण्यः तदा भागवतं लभेत्। परीक्षिते कथा वक्तुं सभायां संस्थिते शुके सुधाकुम्भं गृहीत्वैव देवास्तत्र समागमन्। शुकं नत्वा वदं सर्वे स्वकार्यकुशलाः सुराः कथासुधां प्रयक्षस्व गृहीत्वैव सुधामिमाम्। एवं विनिमये जाते सुधाराज्ञा प्रपीयतां प्रपास्यामो वयं सर्वे श्रीमद्भागवतामृतम्। क्व सुधा क्व कथा लोके क्व काचः क्व मणिर्महान् ब्रह्मरातो विचार्यैवं तदा देवाञ्जहासः। अभक्तांस्तांश्च विज्ञाय न ददौ स कथामृतं। श्रीमद्भागवती वार्ता शुराणामपि दुर्लभा राज्ञो मोक्षं तदा वीक्ष पुरा धातापि विस्मितः। सत्यलोके तुला बद्ध्वा तोलयत्साधनान्यजः लघुन्यन्यानि जातानि गौरवेण इदं महत्। तदा ऋषिगणाः सर्वे विस्मयं परमं ययौ मेनिरे भगवद्रूपं शास्त्रं भागवतं कलौ पठनाश्रवणात् सद्यो वैकुण्ठफलदायकम्। सप्ताहेन श्रुतं चैतत् सर्वथा मुक्तिदायकं। सनकाद्यैः पुरा प्रोक्तं नारदाय दयापरैः यद्यपि ब्रह्मसम्बन्धात् श्रुतमेतत्सुरर्षिणा सप्ताहश्रवणविधिः कुमारैस्तस्य भासितः। शौनक उवाच
लोकविग्रहमुक्तस्य नारदस्यास्थिरस्य च विधिश्रवे कुतः प्रीतिः संयोगः कुत्र तैः सह। सूत उवाच अत्र ते कीर्तयिष्यामि भक्तियुक्तं कथानकं सुखेन मम यत्प्रोक्तं रहस्यं विचार्य च। एकदा हि विशालायां चत्वार ऋषयो मलाः सत्संगार्थं समायाता ददृशुस्तत्र नारदं। कुमारा ऊचुः कथं ब्रह्मन् दीनमुखः कुतश्चिन्तातुरो भवान् त्वरितं गम्यते कुत्र कुतश्चागमनं तव। इदानीं शून्यचित्तोऽसि गतवित्तो यथा जनः तवेदं मुक्तसङ्गस्य नोचितं वद कारणम्। नारद उवाच अहं तु पृथिवीं जातो ज्ञाता सर्वोत्तममिति पुष्करं च प्रयागं च काशीं गोदावरीं तथा हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम् एवमादिषु तीर्थेषु भ्रममाण इतस्ततः नापश्यं कुत्रचित् शर्म मनस्सन्तोषकारकं कलिना धर्ममित्रेण धैर्यं बाधिताधुना। सत्यं नास्ति तपः शौचं दयादानं न विद्यते उदरं हरिणो जीवा बराकाः कूटभाषिणः मन्दासु मन्दमतयो मन्दभाग्या हि उद्धृताः पाखण्डनिरताः सन्तो विरक्ताः सपरिग्रहाः। तरुणी प्रभुता गेहे शालको बुद्धिदायकः कन्या विक्रयिणो लोभात् दम्पतीनां च कल्कनम्। आश्रमायवनयुद्धा तीर्थानि सरितस्तथा देवतायतनान्यत्र दुष्टै नष्टानि भूरिशः। न योगी नैव सिद्धो वा न ज्ञानी सत्क्रियो नरः कलिदावानलेनाद्य साधनं भस्मतां गतम्। अट्टशूला जनपदा शिवशूला द्विजातयः कामिन्यः केशशूलिन्यः सम्भवन्ति कलाविह। एवं पश्यन् कलेर्दोषान् पर्यटन्नवनीमहं यामुनं तटमापन्नो तत्र लीला हरेरभूत्। तत्राश्चर्यं मया दृष्टं श्रूयतां तन्मुनीश्वराः। एकदा तु तरुणी तत्र निखण्या खिन्नमानसा वृद्धौ द्वौ पतितौ पार्श्वे निःश्वसन्तावचेतनौ शुश्रूषन्ति प्रबोधन्ति रुदती च तयो पुरः। दक्षदिक्षु निरीक्षन्ति रक्षितारं निजं वपुः विज्यमाना शतस्त्रीभिर्बोध्यमाना मुहुर्मुहुः। दृष्ट्वा दूरात् कतः सोऽहं कौतुकेन तदन्तिकं मां दृष्ट्वा चोत्थिता बाला बिह्वलाच्चाब्रवीद्वचः। बालोवाच भो भो साधो क्षणं तिष्ठ मम चिन्तामपि नाशय दर्शनं तव लोकस्य सर्वधा हरं परं। बहुधा तव वाक्येन दुःखशान्तिर्भविष्यति यदा भाग्यं भवेद्भूरि भवतो दर्शनं तदा। नारद उवाच कासि त्वं काविमौचे मा नार्यः काः पद्मलोचना वद देवि सविस्तारं स्वस्य दुःखस्य कारणम्। बालोवाच अहं भक्तिरिति ख्याता इमौ मे तनयौ मतौ ज्ञानवैराग्यनामानौ कालयोगेन जर्जरौ।
गङ्गाद्या सरितश्चेमा मत्सेवार्थं समागता तथापि न च मे श्रेयः सेविताया सुरैरपि इदानीं शृण्वद्वार्तां सचित्तस्त्वं तपोधन वार्ता मे वितताप्यस्ति तां श्रुत्वा सुखमावह उत्पन्ना द्रविडे साहं वृद्धिं कर्णाटके गता क्वचिन् महाराष्ट्रे गुर्जरे जीर्णताङ्गता तत्र घोरकलेर्योगात् पाखण्डैः खण्डिताङ्गका दुर्बलाहं चिरं याता पुत्राभ्यां सह मन्दतां वृन्दावनं पुनः प्राप्य नवीनैव सुरूपिणी जाताहं युवती सम्यक् प्रेष्ठरूपा तु साम्प्रतम् इमौ तु शयितावत्र सुतौ मे क्लिश्यतश्रमान् इदं स्थानं परित्यज्य विदेशं गम्यते मया जरठत्वं समायातौ तेन दुःखेन दुःखिता साहं तु तरुणी कस्मात् सुतौ वृद्धा विमौ कुतः त्रयाणां सहचारित्वात् वैपरीत्यं कुतस्थितं घटते जरठा माता तरणौ तनयाविति अतः शोचामि चात्मानं विस्मयाविष्टमानसा बदयोगनिधे धीमन् कारणं चात्र किं भवेत् नारद उवाच ज्ञानेनात्मनि पश्यामि सर्वमेतत्तवानघे न विषादस्त्वया कार्यो हरिषं ते करिष्यति सूत उवाच क्षणमात्रेण तज्ज्ञात्वा वाक्यमूचे मुनीश्वरः नारद उवाच श्रुष्वावहिता बाले युगोऽयं दारुणः कलिः तेन लुप्तः सदाचारो योगमार्गस्तपांसि च जना अघासुरायन्ते साक्ष्यदुष्कर्मकारिणः यसन्तो विषीदन्ति प्रहृष्यन्ति ह्य साधवः दत्ते धैर्यं तु यो धीमान् स धीरः पण्डितोऽथवा अस्पृश्यानवलोक्येयं शेषभारकरीधरा वर्षे वर्षे क्रमा जाता मङ्गलं नापि दृश्यते न त्वामपि सुतैः साकं कोऽपि पश्यति साम्प्रतम् उपेक्षितानुरागान्धैर्जर्जरत्वेन संस्थिता वृन्दावनस्य संयोगात् पुनस्त्वं तरुणी नमा धन्यं वृन्दावनं तेन भक्तिर्नृत्यते यत्र च अत्रेमौ ग्राहका भावान् न जरामपि मुञ्चतः किञ्चिदात्मसुखेनेह प्रसुप्तिर्मन्यते नयोः भक्तिरुवाच कथं परीक्षिता राज्ञा स्थापितो ह्यशुचिकलिः प्रवृत्ते तु कलौ सर्व सारः कुत्र गतो महान् करुणापरेण हरिणाप्यधर्मः कथमिक्षते इमं मे संशयं छिन्धे तद्वाचा सुखितास्म्यहम् नारद उवाच यदि पृष्ठस्त्वया बाले प्रेमतः श्रवणं कुरु सर्वं वक्ष्यामि ते भद्रे कश्मलं ते गमिष्यति यदा मुकुन्दो भगवान् क्ष्मां त्यक्त्वा स्वपदं गतः तद्दिनात् कलिरायातः सर्वसाधनबाधकः दृष्टो दिग्विजये राज्ञा क्षीणवः शरणं गतः न मया मारणीयोऽयं सारंग इव सारभुक यत्फलं नास्ति तपसा न योगेन समाधिना तत्फलं लभते सम्यक् कलौ केशवकीर्तनात्
एकाकारं कलिं दृष्ट्वा सारवत्सारनीरसं विष्णुरातस्थापितवान् कलिजानां सुखाय च कुकर्माचरणासारः सर्वतो निर्गतोऽधुना पदार्थाः संस्थिता भूमौ बीजहीनास्तुषा यथा विप्रैर्भागवती वार्ता गेहे गेहे जने जने कारिता कणलोभेन कथासारस्ततो गतः अत्युग्रभुरिकर्माणो नास्तिकारौरवाजनाः तेऽपि तिष्ठन्ति तीर्थेषु तीर्थसारस्ततो गतः कामक्रोधमहालोभः तृष्णा व्याकुलचेतसः तेऽपि तिष्ठन्ति तपसि तपः सारस्ततो गतः मनसश्चाज्जया लोभात् दम्भात् पाखण्डसंश्रयात् शास्त्रानभ्यसनाच्चैव ध्यानयोगफलं गतं पण्डितास्तु कलत्रेण रमन्ते महिषा इव पुत्रस्योत्पादने दक्षा अदक्षा मुक्तिसाधने न हि वैष्णवता कुत्र सम्प्रदायपुरःसरा एवं प्रलयतां प्राप्तो वस्तुः सारः स्थले स्थले अयं तु युगधर्मो हि वर्तते कस्य दूषणम् अतस्तु पुण्डरीकाक्षः सहते निकटे स्थितः सूत उवाच इति तद्वचनं श्रुत्वा विस्मयं परमं गता भक्तिरुचे वचो भूयः श्रूयतां तच्च शौनक भक्तिरुवाच सुरर्षे त्वं हि धन्योऽसि मद्भाग्येन समागतः साधूनां दर्शनं लोके सर्वसिद्धिकरं परं जयति जगति मायां यस्य कायाधवस्ते वचनरचनमेकं केवलं चाकलय्य ध्रुवपदमपि जातो यत्कृपातो ध्रुवोऽयं सकलकुशलपात्रं ब्रह्मपुत्रं नतास्मि। जय जय श्री पद्मपुराणे उत्तरखण्डे श्रीमद्भागवत महात्म्ये भक्तिनारद समागमो नाम प्रथमोऽध्यायः।